माधवाय नमः ओं केशवाय नमः ओं ऋषिकेशाय गोविन्दाय नमो नमः स्तोत्रच्छाल्यम् अपवित्रः पवित्रो वा सर्वावस्थानगतोऽपि वायाश्वरे पुण्डरीकाक्षान्तराभ्यान्तरामुखी पुण्डरीकाक्षापनाक हरिः ॐ स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः भूगाभ्युषववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्रीमादरः सुभञ्जावानभ्यदते कुजगमया किर्जिह्वामनवः सूरचक्षतोऽभ्यशवे नो देवा अवसागमन्यः भद्रङ्करणेभिः शरणुयामदेवा भद्रं पश्येमाक्षभिर्षधराः स्थिरैरङ्गै दुष्टुभागुंस्तनो बिभ्रदेवहि देवहि दञ्जदायुः शतमिन्नुसरदो अन्तिदेवायुत्रानश्चकराजरसन्दनो नाम द्रविदरो भवन्ति मानो मधियारेरिकदायुर्गन्धोः अजितिर्द्यौरतिथिरन्तरिक्षमतिर्माता सपुतरः विषवे देवा अदिते पञ्चजना अदितिर्जातमदितिर्जानितवम्माद्योः शान्तिरो गदया शान्तिः वनस्पतया शान्तिर्विषवे देवा शान्तिर्मा शान्तिः गिरे जतो यतः समीहसे ततो नो अभयं कुरु गणपतिगुं भवामहे प्रियाणां त्वा प्रियपतिगुं भवामहे निधीनां त्वा निधिपतिगुं भवामहे आहमजानि गर्भधमात्मजासि गर्भधम् अम्बे अम्बिके बालिके नमानयति कश्चन तत्सभगः काम्बीलवासिनीं मां शान्तिर्भवतु।